भाग्यदायिनी रूपम देहि जयं देहि यशो देहि त्विशो जहि। नमो नमः सारस्वत सेविनः संस्कृतानुरागिणः अस्माकं प्रियाः श्रोतारः सर्वादौ नवरात्रि पर्वणः सर्वेषां कृते शुभकामनाः। संस्कृत साप्ताहिकी कार्यक्रमस्य अस्मिन् अंके अहम् कार्यक्रम प्रस्तोत्री साधना शर्मा भवताम् सर्वेषां स्वागतम् अभिनन्दनम् च करोमि। प्रियाः श्रोतारः प्रस्तौति सुभाषितम् अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। अनंत पारं किल शब्दशास्त्रं स्वल्पं तथायुः बहवश्च विघ्नाः सारं ततो ग्राह्यमपास्य फल्गुः हंसहि यथा क्षीरमिवाम्बुमध्यात्। इस संसार में शास्त्र अनंत कहे गए हैं, जिनकी कोई सीमा नहीं और इनको पढ़ने का सभी के पास समय भी नहीं। इसीलिए विद्वानों ने बताया है कि शास्त्रों से केवल मुख्य बातों को उसी प्रकार से ग्रहण करना चाहिए जिस प्रकार हंस जल में से केवल दूध को ग्रहण करता है। ज्ञातं खलु सुभाषिते विद्यायाः कृते उक्तमेव विद्याः समस्ताः तव देवि भेदाः। इदानीं देव्याः स्तुतिं गायति अस्माकं सहयोगी रूपलाल शर्मा प्रसंगांशे। वेद्यो दाम सम प्रभं मृगपति कंधस्थितं भीषणं कन्याभि करवालखेट विलस महर्षि नहि वक्तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय च शुभभयस्य मतिं करोतु नाशाय च शुभभयस्य मतिं करोतु। रमणीया इयं स्तुतिः। उक्तं हेतुः समस्त जगतां त्रिगुणापि दोषैः समस्त जगतां वार्ताः श्रावयति इदानीम् अस्माकं सहयोगी सुरेश चंद्र शर्मा।
प्रधानमंत्री नरेन्द्र मोदी मंगलवासरे जापानस्य पूर्व प्रधानमन्त्रिणः शिंजो आबे इत्येतस्य अन्तिम संस्कार कार्यक्रमे भागं गृहीतवान्। जापानस्य स्वीय यात्रावधौ श्रीमोदी स्वीय समकक्षेण जापान देशीय प्रधानमन्त्रिणा फुमियो किशिदः इत्यमुना सह द्विपक्षीयां मन्त्रणां विहितवान्। प्रधानमन्त्रिणा नरेन्द्र मोदिना सूरतनगरे 4,3,000,000,000 रूप्यकेभ्यः अधिक मूल्ययुतानां विकास परियोजनानां शिलान्यासम् उद्घाटनञ्च कृतवान्। प्रधानमन्त्री नरेन्द्र मोदी मुम्बई वन्दे भारत एक्सप्रेस इत्याख्यस्य रेलयानस्य गांधीनगर रेल स्थानकात् हरित ध्वजोद्दोलनपूर्वकं शुभारम्भं विहितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः 68वें राष्ट्रिय चलचित्र पुरस्कार समारोहे भागं गृहीत्वा पुरस्कारान् वितरितवती। भारत शासनेन सेवानिवृत्तः पूर्व सेना प्रमुखः अनिल चौहानः अग्रिमः प्रमुख रक्षाध्यक्ष रूपेण नियुक्तः। भगवत्याः दुर्गा मातुः नवदिवसीयं नवरात्र पर्व अशेषे हि देशे सश्रद्धेन सोत्साहेन चामान्यते। भारत दक्षिण अफ्रीकयोः मध्ये अनुवर्तमानायाः त्रिस्पर्धात्मिकायाः 20-20 स्पर्धा मालिकायाः प्रथमा स्पर्धा भारतेन विजिता। श्रुताः अस्माभिः साप्ताहिकी वार्ताः। अद्य अस्माभिः सह संवादाय समुपस्थितोऽस्ति संस्कृतस्य विद्वांसः। संवादं साधयति सुनील जोशी। महर्षि बादरायण व्यास सम्मानेन सम्मानितः बहुभाषा कोविदः उज्जैनस्य महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानस्य च सचिवः प्रोफेसर विरूपाक्षः जड्डीपाल वर्यः अद्य विराजते अस्माभिः सह आकाशवाण्याः कार्यक्रमे संस्कृत साप्ताहिकी इत्यत्र। आचार्य, अत्र भवताम् हार्दम् स्वागतम् कार्यक्रमे अस्मिन्। अस्मदीय संस्कृत साप्ताहिकी निर्मातृ वृन्द पक्षतः, आकाशवाणी श्रोतृ पक्षतश्च। अद्य भवताम् पुरस्तात् अहम् उपस्थितः अस्मि। भवताम् समेषाम् नमो वाकाः समर्प्यन्ते। आचार्य, महर्षिणा सान्दीपिन्या कथम् एकं महत् शिक्षण केन्द्रस्य स्थापना कृता पुरा काले, का च अस्ति तेषां शिष्य सम्पदा इति विषये अस्मिन् वयं स्मः ज्ञातुकामाः सर्वप्रथमम्। महाभारत काले उज्जयिन्यां महर्षेः सान्दीपनेः प्रसिद्धं विद्याकेन्द्रमासीत्। तच्च विद्याकेन्द्रं पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च चतुर्दश इति निर्दिष्टानां चतुर्दश विद्यानाम् अथ च चतुष्षष्टिकलानां च प्रसिद्धं विद्याकेन्द्रमासीत्। तस्मिन् केन्द्रे सहस्रशः विद्यार्थिनः भारतस्य नानादिग्भ्यः समागत्य विद्याध्ययनं कुर्वन्ति स्म, कलानाम् अध्ययनं कुर्वन्ति स्म। तत्र एतादृशं प्रसिद्धं विद्याकेन्द्रम् इति सर्वत्र प्रथितमासीत्। भगवान् श्रीकृष्णः, तद्भ्राता बलरामः, तयोः मित्रं सुदामा च अस्मिन् गुरुकुले अध्ययनम् अकार्षुः। तस्य उल्लेखः भागवतपुराणस्य दशमे स्कन्धे इत्थम् उपलभ्यते। अथो गुरुकुले वासम् इच्छन्तौ उपजग्मतुः काश्यं सान्दीपनिं नाम ह्यवन्ति पुरवासिनम्। आचार्य, वर्तमाने समये महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानम् इति नामकं यत् संस्थानम् अस्ति प्रसिद्धम्, अस्य प्रतिष्ठानस्य कानि सन्ति मुख्योद्देश्यानि? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः अस्ति। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य पुनः प्रचारः भवेत्। सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः तदा एव साध्यः भवति यदि प्रतिग्रामम् अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रियादर्शवेदविद्यालयस्वरूपः प्रसिद्धः वेदविद्यालयः स्थाप्यते, यस्मिन् वेदविद्यालये वेदविद्यया सह आधुनिकाः अपि
विद्या विशेषाः अस्माभिः पाठ्यन्ते तत्र परिष्कृत मनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेदविद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आचार्य, यथा इतिहासकाराः सामाजिकाः कथयन्ति यत् वैदिकी संस्कृतिः अस्ति विश्वस्य पुरातनी अद्वितीया च संस्कृतिः, परञ्च अधुना वैदिक गुरुकुलानां विद्यार्जन केन्द्राणां संख्या न्यूनतरा भवति अस्माभिः दृश्यते च। अहं भवता ज्ञातुम् इच्छामि यत् केन प्रकारेण जनसमुदायं पुनः अस्याः वैदिकी शिक्षायाः महत्वेन सह योजयितुं शक्यते प्रतिदिनम्। अस्मिन् विषये किम् अस्ति भवतां मन्तव्यम्? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य पुनः प्रचारः भवेत्। सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः तदा एव साध्यः भवति यदि प्रतिग्रामम् अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रियादर्शवेदविद्यालयस्वरूपः प्रसिद्धः वेदविद्यालयः स्थाप्यते, यस्मिन् वेदविद्यालये वेद विद्यया सह आधुनिकाः अपि विद्याविशेषाः अस्माभिः पाठ्यन्ते तत्र परिष्कृतमनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेदविद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आचार्य, वैदिक्याः संस्कृत्याः यन्निदर्शनं भवता प्रतिपादितं तेन वयं सर्वे जाताः लाभान्विताः, किञ्च अमुं महत्त्वं विज्ञाय विश्वम् आलोकयितुम् अस्माकं युवानः जिज्ञासवश्च भवतां प्रतिष्ठानेन सह अवश्यं भविष्यन्ति संयुक्ताः इति अहं मन्ये। अस्य संवादस्य कृते भवते अतिशयो धन्यवादः। नमो नमस्ते। आकाशवाण्याः संस्कृत साप्ताहिकी नामके कार्यक्रमे एषः अवसरः कल्पितः इति अहं महर्षि सान्दीपनि राष्ट्रिय वेदविद्या प्रतिष्ठानस्य पक्षतः आकाशवाण्याः अधिकारिणः प्रति मम धन्यवादान् आविष्करोमि। प्रणामाः, नमस्काराश्च। श्रुतः अस्माभिः ज्ञानप्रदः साक्षात्कारः। संस्कृते विविध ज्ञानैः आप्लाविताः वयम्। इदानीं संस्कृतवार्ताभिः संवलितं दिग्दर्शनं प्रस्तौति पुरुषोत्तम शर्मा। दिल्लीस्थे केन्द्रीय संस्कृत विश्वविद्यालये गुरुवासरे प्रमाणवार्तिक बौद्ध दर्शनयोः तुलनात्मकं विमर्शम् अधिकृत्य द्विदिवसीया अन्ताराष्ट्रिया संगोष्ठी आरब्धा। अस्यां संगोष्ठ्यां विविधेभ्यः संस्थानेभ्यः समागतैः विद्वद्भिः सारगर्भिताः विचाराः प्रस्तुताः। दिल्लीस्थे श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये बुधवासरे श्री शंकर शिक्षायतनम् वैदिक शोध संस्थानेन मोतीलाल शास्त्री स्मारकम् व्याख्यानम् आयोजितम्। अत्रावसरे ऋषि सम्मान समारोह कार्यक्रमः अपि अभवत्। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे गुरुवासरे इन्दिरा गांधी राष्ट्रिय मुक्त विश्वविद्यालयस्य केन्द्रोपवेशनम् आयोजितम्। अस्मिन् उपवेशने उभाभ्याम् संस्थाभ्याम् सहयोगपत्रमेकम् हस्ताक्षरितम्। बालाः कथं विस्मरणीयाः? इदानीं बालानां प्रभागे प्रस्तूयते एका कथा। अहं बाल भारती पब्लिक विद्यालयस्य सप्तमी कक्षायाः छात्रा काव्या पंचतंत्रस्य कथां श्रावयामि। अस्य शीर्षकम् अस्ति वणिक सेवकयोः कथा। वर्तमान नगरे एकः कुशलः आपणिकः आसीत्। एकदा सः निज कन्यायाः विवाहम् उपलक्ष्य भोजनस्य आयोजनम् अकरोत्। तस्मिन् आयोजने तस्य राज्यस्य नृपः प्रजाजनाः च आमन्त्रिताः आसन्। आपणिकः सर्वेषां बहुमानम् अकरोत्। कश्चन सेवकः तत्र आसन्दिकायाम् उपविशति।
क्रुद्धः आपणिकः तं बहिः निष्कासितवान्। अनेन व्यवहारेण सेवकः लज्जितः भवति। सः एतस्य प्रतिकारं कर्तुम् इच्छति। एकदा सेवकः नृपस्य कक्षे सम्मार्जन कार्यं करोति स्म। नृपम् अद्य निद्रायां ज्ञात्वा सः अवदत् एतस्य आपणिकस्य ईदृशं दुस्साहसं यत् राज्ञा सह दुर्व्यवहारं करोति। सेवकस्य वार्तां श्रुत्वा नृपः सशंकितः जातः। सः राजसभायाम् आपणिकस्य आवागमनं निषिद्धम् अकरोत्। अग्रिम दिने आपणिकस्य आगमने प्रहरेण तम् अन्तर्गमनात् निवारयन्ति। तत्र उपस्थित सेवकः एतत् सर्वं दृष्ट्वा तस्य उपहासं करोति। आपणिकः अधुना सर्वं वृत्तम् अवगच्छति। एकदा आपणिकः तं सेवकं निजगृहम् आहूय तस्य बहुसेवा सत्कारम् अकरोत्। उपहारं दत्त्वा तं क्षमायाचनं करोति। सेवकः प्रसन्नो भूत्वा तं तस्य सम्मानं पुनः प्राप्येतुं कथयति। अग्रिम दिने पुनः नृपम् अद्य निद्रायां मत्वा सः बुद्बुदं करोति। हे भगवन्, माकं मूर्खं नृपः स्नानागारे कर्कटीं खादति। इति श्रुत्वा नृपः क्रुद्धः भवति। सेवकः अपि क्षमायाचनं करोति। नृपः अचिन्तयत् यदि एषः सेवकः मम विषये एवं कथयति तहि अवश्यमेव एव तस्य आपणिकस्य विषये अपि अनिश्चितम् एव कथयति स्म। अग्रिम दिने नृपः आपणिकम् आहूय तस्य सम्मानं करोति। एक भारत श्रेष्ठ भारत इत्यंशे प्रस्तुयन्ते पंचवाक्यानि संस्कृत हिंदी गुजराती भाषासु अस्माकं सहयोगिन्या मुदिता वेतालेन। प्रथमं वाक्यमस्ति, भारत देशः उत्सव प्रियो देशः अस्ति। पहला वाक्य है, भारत उत्सव प्रिय देश है। गुजराती में भारत पर्व प्रिय देश छे। द्वितीयं वाक्यमस्ति, अत्र धार्मिकोत्सवाः सांस्कृतिकोत्सवाः राष्ट्रियोत्सवाः च परिपाल्यन्ते। दूसरा वाक्य है, यहाँ अनेक धार्मिक सांस्कृतिक और राष्ट्रीय उत्सव मनाए जाते हैं। गुजराती में अहिया अटेले के भारत मा केटलाय धार्मिक सांस्कृतिक अने राष्ट्रीय पर्व मनाववामा आवे छे। तृतीयं वाक्यमस्ति, स्वतंत्रता दिवसः गणतंत्र दिवसः गांधी जयंती च अस्माकं राष्ट्रियोत्सवाः सन्ति। तीसरा वाक्य है, स्वतंत्रता दिवस गणतंत्र दिवस तथा गांधी जयंती हमारे राष्ट्रीय उत्सव हैं। गुजराती में स्वतंत्रता दिवस गणतंत्र दिवस अने गांधी जयंती हमारा राष्ट्रीय पर्व छे। चतुर्थम वाक्यमस्ति, गांधी जयंती अक्टूबर मासस्य द्वितीय दिनांके आमान्यते। चौथा वाक्य है, गांधी जयंती 2 अक्टूबर को मनाई जाती है। गुजराती में गांधी जयंती बीजी अक्टूबर ना रोज मनावामा आवे छे। पंचमं वाक्यमस्ति, अस्मिन् दिने महात्मा गांधी ने श्रद्धांजलि ही समर्प्यते। पांचवा वाक्य है, इस दिन महात्मा गांधी जी को श्रद्धांजलि समर्पित की जाती है। गुजराती में आ दिवसे पूज्य महात्मा गांधी जी ने श्रद्धांजलि आपवामा आवे छे। धन्यवाद। महात्मा गांधिनः उक्तमेव यत् मैन इज द प्रोडक्ट ऑफ हिज थिंकिंग। इदानीं सरामः आन्वीक्षिकी प्रभागं प्रति। अक्टूबर मासस्य द्वितीय दिनांके महात्मा गांधिनः जन्मदिवसः पुनः श्रीलाल बहादुर शास्त्रीनः जन्मदिवसश्च आसीत्। सम्प्रति समागता अस्ति अवसान वेला। भो सुरिद्वर्यः, अस्माकं ईमेल संकेतः अस्ति sanskrit@gmail.com। भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यम् ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। आगामिनि सप्ताहे अस्मिन्नेव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत् शुभम् मङ्गलम्।